तृतीयम् एककं स्वास्थ्यं जीवनं। मनसः शरीरस्य च आरोग्याय भक्षणम् अतीव प्रधानं भवति। सुरभिरुचिकरं च भोजनम् आह्लादकरमेव, तथा शुद्धं पोषकसमृद्धं च भोजनम् आरोग्याय अनिवार्यमेव। विविधाः क्रीडाः व्यायामश्च आरोग्यवर्धकाः भवन्ति। तृतीयेऽस्मिन् एकके अन्नम् आरोग्याय हाकी चेति द्वौ पाठौ स्तः। श्लोकं पठित्वा तस्य आशयम् अधिकृत्य चर्चां करोतु। पानीयं सलिलं चैव प्राणवायुश्च भोजनं शुद्धं स्वास्थ्याय कल्पन्ते सन्देहो न कदाचन। जीवनाय अत्यन्तम् अपेक्षितं भवति भोजनं। भोज्यं मनः शरीरयोः सौख्याय सन्तोषाय च कल्पन्ते। आरोग्यसंरक्षणे आहारस्य प्रथमं प्रधानञ्च स्थानं वर्तते। छान्दोग्योपनिषदः स्वीकृता एषा कथा भोजनस्य प्राधान्यं सूचयति। उद्दालकमहर्षेः पुत्रः भवति श्वेतकेतुः। 12 वर्षं यावत् गुरुकुले विद्याभ्यासं समाप्य सः पितुः समीपं प्रत्यागच्छति। दीर्घकालानन्तरं समागतं पुत्रं वीक्ष्य सन्तुष्टः उद्दालकः कुशलप्रश्नानन्तरं तम् अपृच्छत्। पुत्र श्वेतकेतो, गुरोः सकाशात् किं किम् अपठः? वेदान् तथा शास्त्राणि च सम्यक् अपठम्। अस्तु पुत्र, सौम्य, अन्नस्य प्राधान्यमधिकृत्य पठितं वा? तत् अधिकतया ज्ञातुम् इच्छामि। पुत्रस्य जिज्ञासया उद्दालकः तत् बोधयितुम् अभिलषति। पुत्र, गच्छ, 15 दिनानि यावत् त्वं निराहारो भव, यथेष्टं जलं पिब। ताता, एवमस्तु। 15 दिनानि उपवासं कृत्वा क्षीणः श्वेतकेतुः पितुः समीपं प्रत्यागच्छति। ताता, अहम् आगतः। वत्स, गुरोः किम् अधीतं तत् वद। भो पिता, अहं नितरां श्रान्तः, पठितं सर्वं न स्मरामि। एवं चेत् इदानीं गच्छ, अन्नं भुक्त्वा विश्रमं कुरु। भोजनस्य विश्रमस्य च अनन्तरं पितरं समेत्य श्वेतकेतुः पठितं सर्वं वदति। पुत्र, अधुना पठितं सर्वं कथं स्मरसि? भोजनानन्तरं मे आरोग्यं लब्धं, तदा सर्वं स्मरामि। वत्स, त्वया उक्तं सत्यमेव। अन्नं विना शरीरस्य नाशो भवति, शरीरे मनसि च क्षीणे बुद्धिः न प्रवर्तते। पिता, अन्नम् आरोग्याय अनिवार्यम् इति सम्यक् अवगतम्।